अद्यैतादि पूर्वसङ्कल्पसिद्धिरस्तु। कृतकौशिक उत्पन्नस्य पवित्र नाम देवेन्द्र अश्वत्पुत्री गर्भगोति उत्पन्नस्य हेमा नाम देव्यं मम भनौँ आफ्नो नाम आउँदा तथा च काश्यप उत्पन्नस्य नर्मदा दुर्गा नाम देव्यम् अमुककर्मं दीपकलश गणेश पूजनं रमासहित श्री सत्यनारायण देवता पूजन कर्मणि निमित्तार्थकं पञ्चपर्णहोमपूर्वकं प्रधानभूतेभ्यो देवेभ्यो गणपत्यादि पञ्चदान देवेभ्यो विनायकादि पञ्चलोकपालेभ्यो सूर्यादि नवग्रहेभ्यो ईश्वरादि देवेभ्यो अग्न्यादि पतिदेवेभ्यो इन्द्रादि च दिक्पालेभ्यो ध्रुवद्रष्ट वसुभ्यो भ्रातृजातस्त्रिभ्यो वीरभद्र एकादश रुद्रभ्यो गौरादि षोडश मातृभ्यो आवादि सप्तमरुद्भ्यो विनायक ब्रह्म विष्णु रुद्र वनस्पतिभ्यो प्रधान देवताभ्यस्तथा चतुष्षष्टिभ्यो पयपञ्चभ्यो खत विष्णुभ्यो द्वादश देवताभ्यो द्वादश शान्तिभ्यो खटपात्रङ्गेभ्यो पञ्चभगेन्द्रेभ्यो पञ्चब्रह्मभ्यो गायत्री सावित्री सरस्वती लक्ष्मी चण्डे मार्गदेवताय देवरालय वास्तुदेवाय गोष्ठीदेवताय क्षेत्रपालाय ग्रामदेवाय स्वर्गपाताल वासुदेव मित्रलोकपालाय मानधाते तीर्थराजाय पुनः दिक्पाले स्थितिभ्यो नक्षत्रेभ्यो योगेभ्यो बारेभ्यो कणेभ्यो भातेभ्यो मेघेभ्यो समुद्रेभ्यो नदीभ्यो इष्टदेवताभ्यो कुलदेवीभ्यो स्थापितदेवीभ्यो भैरवाय र भैरवे विघ्नवासिने स्थान विसर्जिपति देवताभ्यो पञ्चपाण्डेभ्यो पितृभ्यो वैष्णवराय उत्तराङ्ग भूर्भुवस्वरग्नि वरुण सवितुर् विष्णुदेव सोमं प्रजापति सृष्टिकृत्यभ्यो इति माज्यादि हवनी द्रव्य यथासङ्ख्यं अहं करिष्ये। छोडिदिने एकपालि फुल्ने राखेको छ। हरि ओम। गणेशो भास्करो देवी शिव विष्णु च पञ्चम पञ्चतन नाम कथिता पञ्चदेवता विनायक तथा दुर्गा वायु राकाश एव च नाशते व्यास पञ्चति लोकपाल प्रकृतित सूर्य सोमस भौमस बुध भार्गव स्वयं केतु च कथिता सुमङ्गल ईश्वर स्कन्द विष्णु वर्म सचिपति यमकालस चित्रगुप्त इत्येते आदि देवता अग्निरापकर विष्णु रञ्जित प्रजापति सर्ववर्ण कर्मको प्रकृति देवता इन्द्राग्नि यम नरुत वरुण नरक विदु ईशु वर्म तथा दिक्पाल प्रकृतिका दुर्वादि अष्टदशवो द्वादश वीरभद्र एकादश गौरादिमादि षोडश आवधि मरुत सप्त विनायक विधिहरि ध्रुवचाक्र तथा वृत्त वनस्पत कर्मणि चतुष्षष्टि पय पञ्च खट पातस कर्म च अनुज्ञेय होमकरण वज्र भव पञ्चेन्द्र पञ्चम पञ्चभूत गायत्री चैव सावित्री वाग्देवी मातृका अन्नपूर्णा लक्ष्मी महाराष्ट्र विनाशिनी चेन्नी देवरालिका गेय वास्तुव्य तथैव च गेरी च क्षेत्रपाल सग्राम देवस्तत्वरं स्वर्गेन्द्र वासुकीश्चैव मित्रलोक तथैव च मान्धाता तीर्थराजश्च वरदराजस्तत्वरं पुनर्दिक्पालक गैस्थित नक्षत्रयोग पारसगण च गातमेक समुद्रक नदीस्थ कुलदेवता स्थापिता देवता कर्णाक भैरवी भैरवी विघ्नवासिनी स्थानदेवता एको सर्वदेवी शुक्रज्योति तथैव च पाण्डव पितरश्च वैष्णव करुण च पूर्णपात्रं ततो दद्यात् बरि होमस्तत्परं गोमुरत्नैरन्यनि रघुवसने चैव देयानि द्विचन्द्रिके यजमाने विशेषत इति होमसूत्राणि। त्यो यता जगेमा चढाइदिनु अब होम गर्दा त यसरी ल यो चौरौनी हटाएर यसरी दुईवटा हातले त्यो तपाईँलाई घिउ चाहिन्छ होइन होइन पर्दैन यसरी दुईटाले यसरी यसरी यो ल यसरी यसो यो चौरौनी हटाउनु मैले स्वाल भन्दैन। हरिओम गणनान्त गणपतिं भवामि नान्त अतिपतिं भवामि निधिनान्त अनिधिपतिं भवामि वसमम आ मजानि गर्भधुमदसी गर्भहदम् ओम गणपति स्वाहा गणपति नमः स्वाहा। हरि ओम ओम आकाशमृतं च हिरण्येन सविता ओम सूर्याय स्वाहा सूर्याय नमः स्वाहा। ओम देवीद्वारा इन्द्रगुण सङ्घाते वीर वीर्य मौनपरस्तेन अवस्थेन तरुणेन कुमारेण च निवत परमहेतुकका तन्नु कन्दं वसुवने वसु दिवस जन्तु यज्ञ ओम देवी स्वाहा देवी नमः स्वाहा। अहिले सानसानो बनाएको नि हुन्थ्यो नि कि ठुलो भयो तर घट्दै जान्छ कि हेर्नु। ओम नमः शम्भवाय च महेश भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च ओम शिवाय स्वाहा शिवाय नमः स्वाहा। अथवा विष्णु ररातमसि विष्णु तुलसी विष्णु सुरसी विष्णु गर्वसी विष्णुवे विष्णु विष्णुवे स्वाहा विष्णुवे नमः स्वाहा। अथवा पञ्चलोकपाल गणनान्त गणपतिं भवामि त्रिनान्त तिरुपतिं भवामि निधिनान्त निधिपतिं भवामि वसो नमः। ओम नमो भगवते वासुदेवाय स्वाहा। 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 त्यो टोपीको सबै हालिदिनु। अच्छा, अब त्यो हुँदै जान्छ, त्यो जल्दै जान्छ। अब हामीले त आरतीलाई सल्काएर बल्ल पूजा गर्नुपर्छ। त्यो ज्योति हालेको छैन। ज्योति हालेको छैन।